सर्वेभ्यः नमो नमः सुसायं च। अद्य वयं कारकाणि कानि इति पश्यामः। क्रियाजनकत्वं कारकत्वम् इति कारकस्य लक्षणं भवति। क्रियायाः जनकः सम्पादकः वा कारकं भवति इत्यर्थः। अथवा करोति क्रियां निर्वर्तयति इति कारकम्। यत् क्रियायाः व्यापारस्य वा निर्वर्तकं भवति, अर्थात् कथमपि साधकं भवति, तत् कारकम् इत्युच्यते। यथा अन्तेवासी गुरुकुले उपाध्यायात् ज्ञानाय मनसा पुस्तकं पठति इति एकं वाक्यम्। अत्र सर्वाणि अपि रूपाणि येन केनापि प्रकारेण पठनरूपक्रियायाः जनकाः वर्तन्ते। तत् कथमिति चेत् अन्तेवासी अर्थात् विद्यार्थी कर्ता भवति, गुरुकुल आधारः भवति, उपाध्यायः अर्थात् आचार्यः अपादानं भवति, ज्ञानम् उद्देश्यत्वेन सम्प्रदानं भवति, मनः प्रकृष्टोपकारकः अस्ति इति कारणेन करणं भवति, पुस्तकं कर्म भवति। एतानि सर्वाणि पदानि एकस्याः एव क्रियायाः निष्पादनं करोति। कस्य? पठनक्रियायाः। अर्थात् क्रियायाः जनकाः सन्ति कारकाणि। यत् क्रियायाः जनकः न भवति तत् कारकं न भवति। यथा हे बालक त्वं रामस्य वस्त्रं पश्य इति एकं वाक्यमस्ति। अत्र पश्य इति क्रियायाः कर्ता त्वम् अस्ति, बालक नास्ति। रामः वस्त्रस्य सम्बन्धः अस्ति, न तु क्रियायाः जनकः भवति। अतः सम्बन्धः षष्ठीविभक्त्यां यत् रूपं भवति तत् सम्बन्धार्थे भवति। सम्बन्धः सम्बोधनं च, अत्र हे बालक इत्यत्र बालक इति सम्बोधनं च कारकं न भवति। कारकस्य भेदाः सन्ति। कर्ता कर्म च करणं सम्प्रदानं तथैव च अपादान अधिकरणं चेत्याहुः कारकाणि षट्। कारकाणि षट् भवन्ति। कर्ता कर्म करणं सम्प्रदानम् अपादानम् अधिकरणं चेति। प्रथमकारकमस्ति कर्ता, स्वतन्त्रः कर्ता। स्वतन्त्रः इत्युक्ते क्रियासम्पादकः इत्यर्थः। कर्तृलक्षणमस्ति कर्तृप्रत्ययसमभिव्याहारे प्रधानीभूतधात्वर्थव्यापाराश्रयत्वं कर्तृत्वम् इति। अर्थात् क्रियासम्पादनस्य विषये यः प्रधानभावेन अर्थात् स्वतन्त्रभावेन विवक्षितः भवति सः कर्ता भवति। सकर्मकधातोः कर्तृवाच्यप्रयोगः कर्मवाच्यप्रयोगश्च भवति। अकर्मकधातोः भाववाच्यप्रयोगः एव भवति। तर्हि कर्तृवाच्यं कर्मवाच्यं भाववाच्यं किमिति ज्ञातव्यं खलु? पश्यामः। कर्तृवाच्ये कर्ता प्रथमाविभक्त्यां, कर्म द्वितीयाविभक्त्यां, तिङन्तक्रियापदस्य पुरुषः वचनं च कर्तुः अनुसारेण भवति। यथा रम्या चित्रं पश्यति,
अत्र रम्या प्रथमाविभक्त्यां चित्रं द्वितीयाविभक्त्यां पश्यति रम्या इति कर्तृपदस्य अनुसारेण भवति। कर्मवाच्ये कर्ता तृतीयाविभक्त्यां कर्म प्रथमाविभक्त्यां क्रियापदं यक्प्रत्ययान्त आत्मनेपदीरूपं च भवति। कर्मवाच्ये क्रियापदस्य पुरुषः वचनं च कर्मणः अनुसारेण भवति। यथा गोविन्देन वेदः पठ्यते, गोविन्देन वेदौ पठ्येते, गोविन्देन वेदाः पठ्यन्ते। भाववाच्ये कर्ता कर्मवाच्यवत् तृतीयाविभक्त्यां भवति। अत्र कर्म न भवति भाववाच्ये। अकर्मकक्रियापदं सर्वदा यक्प्रत्ययान्त आत्मनेपदी प्रथमपुरुष एकवचनरूपं भवति। कुत्र? भाववाच्ये। यथा मया स्थीयते, आवाभ्यां स्थीयते, अस्माभिः स्थीयते। अत्र वाक्यत्रये अपि क्रियापदं प्रथमपुरुष एकवचनरूपे अस्ति। अत्र कारिकाः अपि सन्ति। आदौ कर्तृवाच्यस्य कर्तुर्हि प्रथमा बोध्या क्रिया कर्तृनुसारिणी कर्मणस्तु द्वितीया स्यात् वचनं कर्तृवन्मतम् इति। इदानीं कर्मवाच्यस्य कर्मणः प्रथमा बोध्या क्रिया कर्मानुसारिणी स्यात् सार्वधातुके यच्च धातोरप्यात्मनेपदं कर्तुः स्थाने तृतीया स्यात् कर्मवाच्यस्य संस्थितिः इति। ततः भाववाच्यस्य भाववाच्येन्यपुरुषे वचनं चैकमीदितं कर्तुः स्थाने तृतीया स्यात् सर्वत्रैष क्रमो मतः इति। इदानीं कर्मकारकं पठामः। कर्तुरीप्सिततमं कर्म, अर्थात् कर्ता क्रियया यत्किञ्चित् प्राप्तुम् इष्टतमं मन्यते तत् कर्मकारकं भवति। कर्मकारकेण द्वितीया विभक्तिः भवति। कुत्रचित् अनीप्सितकारकस्यापि कर्मसंज्ञा विधीयते। यथा ग्रामं गच्छन् तृणं स्पृशति। अत्र तृणस्पर्शनं ईप्सितधर्मं कर्म नास्ति। तत्र इच्छा किमपि नास्ति चेदपि एवं सम्भवति। ओदनं भुञ्जानो विषं भुङ्क्ते। अत्रापि ओदनस्य खादनमेव तस्य इष्टतम क्रिया वर्तते, किन्तु सः अज्ञात्वा तस्य इष्टं नास्ति चेदपि सः विषमपि भुङ्क्ते। सः खादितवान् किं विषमपि, तत्र इच्छा नास्ति चेदपि, किन्तु विषम् इति अत्र कर्मकारकेण प्रयुक्तं वर्तते। द्विकर्मकाणां विषये पठामः। अकथितं च इति सूत्रेण अपादानादिविशेषैः अविवक्षितं कारकं कर्मसंज्ञं भवति। तादृशं कर्म अकथितं कर्म, अविवक्षितं कर्म, अप्रधानं कर्म, गौणकर्म इति च नामभिः कथ्यते। दुह्, याच, पच, दण्ड, रुधि, प्रचि, चि, ब्रू, शासु
जि मत् मुषां कर्मयुक् स्यादकथितं तथा स्यात् नी हृ कृष् वहाम्। अर्थः कः? दुह्यादीनां द्वादशानां यत्तथा नी प्रभृतीनां चतुर्णां कर्मणा यत् युज्यते तदेव अकथितं कर्म इति परिगणनं कर्तव्यमित्यर्थः। उदाहरणानि: गां दोग्धि पयः। अत्र पयः इति तद् पयस् सकारान्त नपुंसकलिङ्गशब्दः वर्तते, अतः प्रथमा विभक्ति द्वितीया विभक्ति समानरूपाणि सन्ति। अत्र पयः इति द्वितीया विभक्त्या दत्तं वर्तते। बलिं याजते वसुधां, तण्डुलान् ओदनं पचति, गर्गान् शतं दण्डयति, व्रजम् अवरुणद्धिगां, माणवकं पन्थानं पृच्छति, वृक्षम् अवचिनोति फलानि, माणवकं धर्मं ब्रूते, माणवकं धर्मं शास्ति, शतं जयति देवदत्तं, सुधां क्षीरनिधिं मथ्नाति, देवदत्तं शतं मुष्णाति, ग्रामम् अजां नयति, ग्रामम् अजां हरति, ग्रामम् अजां कर्षति, ग्रामम् अजां वहति। तत्र एकं सूत्रं वर्तते। गतिबुद्धिप्रत्यवसानार्थ शब्दकर्म अकर्मकाणामपि कर्तासनौ इति सूत्रम्। गत्याद्यर्थानां शब्दकर्मणाम् अकर्मकाणां च अनौ यः कर्ता सनौ कर्म स्यात् इति सूत्रार्थः। उदाहरणानि यथा: शत्रूनगमयत् स्वर्गं वेदार्थं स्वानवेदयत्, आशयच्चामृतं देवान् वेदमध्यापयत् विधिम्, आसयत् सलिले पृथ्वीं यस्य मे श्रीहरिर्गतिः। अत्र श्रीहरिः शत्रून् स्वर्गम् अगमयत्। द्वितीयोदाहरणं: श्रीहरिः वेदार्थं स्वान् अवेदयत्, श्रीहरिः देवान् अमृतम् आशयत्, श्रीहरिः विधिं वेदम् अध्यापयत् इति। कर्मलक्षणमस्ति कर्तृवृत्तिव्यापारप्रयोज्यफलवत्वप्रकारक इच्छानिरूपितविषयदाश्रयत्वं कर्मत्वं। अर्थात् संज्ञायाः यस्मिन् रूपे क्रियायाः व्यापारस्य वा फलं भवति तत् कर्म इति उच्यते। अत्र एकः श्लोकः अपि वर्तते। कर्तृवाच्यप्रयोगे तु द्वितीया कर्तृकारके धिक् प्रतीत्यादिभिर्योगे क्रियायाश्च विशेषणे ऋते विनादिभिश्चैव द्वितीया समतामता इति। एवमद्य कर्तृकारकं कर्मकारकं च अपठाम। इतः परं श्वः इतोपि कारकाणि सन्ति, 4 कारकाणि अवशिष्यन्ते, तानि श्वः पठामः। धन्यवादः।